गणेशाय नमः। श्री शिव महापुराणे चतुर्था कोटि रुद्र संहितायाम् अथ चत्वारिंशो अध्याय ऋषि ऊचु। सूत ते वचनं श्रुत्वा परानन्दं वयं गता विस्तरात् कथ्य प्रीत्या तदेव व्रतमुत्तमं कृतं पुरा च केनेः सुतैतद्व्रतमुत्तमं कृत्व्याप्यज्ञानत् शैव प्राप्तं किफलमुत्तमम् मुत्ममा। सूतवाच श्रूयतामृश्य सर्वे कथयामि पुरातनम् इतिहासं निषादस्य सर्वपापप्रणाशनं पुरा कक्षीध्वनिभिर्लो नाम नाहासीद् गुरुद्रुः कुटुम्बी बलवान् क्रूरकर्मपरायणा निरन्तरं वने गत्वा मृगान् हन्ति समनित्यश चौर्यं च विविधं तत्र करोति सं वने वसन् बालयादारभ्य तेनेः कृतं किच्छुभं न हि महान् कालो व्यतीयाय वने तस्य दुरात्मना कदाचिच्छिवरात्रिक्ष प्राप्तासि तत्र शोभना न दुरात्मा संजानाति महोद्वन् निवासकृत एतस्मिन् समये भिल्लो मात्रा पित्रा स्त्रिया तथा प्रार्थितक्षतु श्रुधावृष्टेर्भक्ष्यं देहि वनेचरा इति सम्प्रार्थिता सोऽपि धनुरादाय सत्वरं जगाम मृगहिंसार्थ बभ्राम सकलं वनं दैवयोगात् तदा तेन प्राप्तं किञ्चिदेव हि अस्तं प्राप्स्तदा सूर्यः स वै दुःखमुपागता किं कर्तव्यं गन्तव्यं न प्राप्तं मेध किञ्चन बालाक्षये गृहे तेषां किं प्रतोक्ष भविष्यति मदीयं वै कलत्रं च तस्या किञ्चिद्विष्यति किञ्चित् गृहीत्वा हि मया गन्तव्यं नान्यथा भवेत् इत्थं विचार्य स व्याधो जलाशय समीपगा जलावतरन् यत्र तत्र गत्वा स्वयं स्थितः अवश्यमत्र कक्षिद्वये जीवशैवागमिष्यति तं हत्वा स्वगृहं प्रीत्या यास्यामि कृतकार्यकः इति मत्वा स वै वृक्षमेकं बिलेवेति संज्ञकं समारुहा स्थितस्तत्र जलमादाय भिल्लका कदा यास्ति कक्षिदे कदा हन्यामः पुनः इति बुद्धि समास्थाय स्थितोऽसौ श्रुतृषान्विता तद्रात्रौ प्रथमे यामे मृगी त्वेका समागता तृषार्ता चकिता सा च प्रोत्फालं कुर्वती तदा त्वां दृष्ट्वा च तदा तेन त्वद्वार्थमथोषरा संहृष्टेन द्रुतं बाणं धनुषि स्वे हि सन्ददे इत्येवं कुर्वतस्तस्य जलं बिल्वदलानि च पतितानि हादस्तत्र शिवलिङ्गं भूततः यामस्य प्रथमस्यैव पूजा जाता शिवस्य च तन्महिम्ना हि तस्यैव पातकं गलितं तदा तत्र त्रयं चैव तच्छब्दं श्रुत्वा सा हरिणीभिया व्याधं दृष्ट्वा व्याकुला हि वचनं चेदं ब्रवीत् मृग्युवाच किं कर्तुमिच्छसि व्याध सत्यं वद समाग्रता तच्छ्रुत्वा हरिणीवाक्यं व्याधो वचनं ब्रवीत् व्याधुवाच कुटुम्बं श्रोतितं मेध्य हत्वा त्वां तर्पयाम्यहं दारुणं त्वदचात् श्रुत्वा दृष्ट्वा तं दुर्धरं खलं किं करोमि क गच्छामि उपायं रचयाम्यहम् इत्थं विचार्य सा तत्र वचनं चेदमब्रवीत् मृग्युवाच मन्मासेन सुखं ते स्यादेह्यस्यानर्थ कारिणा अधिकं कं महत्पुण्यं धन्याहं नात्र संशय उपकारकरस्येव यत्पुण्यं जायते वः तत्पुण्यं शक्यते नैव वक्तुं वर्षशतैरपि परं तु शिष्यवो मेध्यवतर्थ
वर्तन्ते स्वाक्षमेखिला भगिन्येतान् समप्यर्व प्रायसे स्वामिनेऽथवा न मे मिथ्या वचस्तस्त्वं हि विजानीहि वनेचर आयासेह पुनक्ष्याहं समीपं तेन संशया स्थिता सत्येन धरणी सत्यनेव च वारिधि सत्येन जलधारक्ष सत्य सर्वप्रतिष्ठितं सुतवाच इत्युक्तोऽपि तया व्याधो न मेने तदचो यदा तदासु विस्मिता भीता वचनं सा ब्रवीत् पुनः ऋग्वाच शृणु व्याध प्रवक्ष्यामि शपथं हि करोमयम् आगच्छेयं यथा तेन समीपं स्वगृहाद्वता ब्राह्मणो वेदविक्रेता सन्ध्याहीन स्त्रीकालकम् स्त्रं स्वामिनो आज्ञां समुल्लङ्घ्य क्रियान्विता कृतघ्ने चैव यत्पापं विमुखे हरे द्रोहिणश्चैव यत्पापं धर्मलङ्घने विश्वासघातके यच्च तथा वैच्छलकर्तरि तेन पापेन लिम्पानि पामि यद्यं नागमे पुनः इत्याधनेकशपथं मृगी कृत्वा स्थिता यदा तदा व्याधः स विश्वस्य गच्छेति गृहं ब्रवीत् मृगी हृष्टा जलं पीत्वा गता स्वाक्षं मण्डलं तावच प्रथमो यामस्तस्य निद्रां विना गता तदीया भगिनी या वै मृगी च परिभाविता तस्य मार्गविचिन्वन्ती हा जगाम जलार्थिनी त्वां पृष्ट्वा च स्वयंभिलोकाशिदानस्य कर्शनं पूर्ववज् जलपत्राणि पतितानि शिवोपरि यामस्य च द्वितीयस्य तेन शम्भोर्महात्मनः पूजा जाता प्रसंगेन व्याधस्य सुखदायिनी मृगी सा प्राह त्वं दृष्ट्वा किं करोषि वनेचर पूर्ववत् कथितं तेन तच्छ्रुत्वा मृगी पुनः धन्याहं ब्रूयता व्याध सफलं देहधारणम् अनित्येन शरीरेण हाहुकारो भविष्यति परन्तु मम बालाक्ष गृहे तिष्ठन्ति चार्भका भर्तरे त्रेताक्षं समप्यर्वहागामिष्याम्यहं पुनः व्याधुवाच तव्या चोक्तं न मन्येऽहं हन्मि त्वां नात्र संशय तच्छ्रुत्वा हरिणी प्राह शप्तं कुर्वती हरे मृग्युवाच शृणु व्याध प्रवक्ष्यामि नागच्छेयं पुनर्यदि वाचा विचलितो यस्तु सुकृतं तेन हारितं परिणीतां स्त्रियं हित्वा गच्छत् यन्यां च यपमान् वेदधर्मसमुल्लङ्घ्य कलिप्तेन च यो व्रजेत् विष्णुभक्तिसमायुक्त शिवनिन्दा करोति य पितरोक्षाहमासाध्य शून्यं चैवाक्रमेदिह कृत्वा च परितापं हि करोति वचनं पुनः तेन पापेन लिम्पामि नागच्छेऽहं पुनर्यदि सुतवाच इत्युक्त शच तया व्याधो गच्छेत्याह मृगीं च सा मृगी च जलं पीत्वा हृष्टा गच्छत् स्वमाक्षमं तावदतीयो यामो वे तस्य निद्रा विना गत एतस्मिन् समये तत्र प्राप्तयामे तृतीयके ज्ञात्वा विलम्बचकितस्तदन्वेषन् तत्परा तद्यामे मृगमद्राक् क्षीजलमार्गगतं ततः पुष्टं मृगं च तं दृष्ट्वा हृष्टो वञ्चरासवे शरं धनुषि सन्धाय हन्तु तं हि प्रचक्रमे तदैव कुवर्तस्तस्य बिल्वपत्राणि कानिचित् तत्प्रारब्धवशादिष्णो पतितानि शिवोपरि तेन तृतीये यामस्य तत्रात्रो तस्य भागयत् पूजा जाता शिवस्यैव कृपालुत्वं प्रदर्शितं
श्रुत्वा तत्र च तं शब्दं कीकरोषीति प्राह स कुटुम्बार्थमहं हन्मि त्वां व्याध शचेति सोऽब्रवीत् तच्छ्रुत्वा व्याधवचनं हरिणो हृष्टमानसा द्रुतमेव च त्वं व्याधं वचनं चेदमब्रवीत् हरिणवाच धन्योऽहं पुष्टिमानद्य भव तृप्तिर्भविष्यति यस्याङ्गनोपकारार्थं तस्य सर्वं वृथा गतं यो वै स्मार्थयुक्तक्ष नोपकारं करोति वै तत्स्मार्थं भवेद्व्यर्थं परत्र नरकं व्रजेत् परन्तु बालकान् सन्वाक् समर्प्य जननी शिशून् आक्षास्याप्यथ तान् सर्वानागमिष्यामहं पुनः इत्युक्तेन स व्याधो विस्मितोऽतीव चेतसि मनाकशुद्मना नष्टः पापपुञ्जो वचो ब्रवीत् व्याधुवाच ये ये समागताक्षात्र ते सर्वे त्वया यथा कथयित्वा गताहात्र नायान्त्यध्यापि वञ्चका त्वं चापि सङ्कटे प्राप्तो व्यलीकं च गमिष्यसि मम सञ्जीवनं चाद्य भविष्यति कथं मृगुवाच शिनु व्याध प्रवक्ष्यामि नानृतं विद्यते मयि सत्येन सर्वं ब्रह्माण्ड तिष्ठत्येव चराचरं यस्य वाणी व्यलीका हि तत्पुण्यं गलितं क्षणा तथापि शिनु वै सत्यां प्रतिज्ञामभिलक् सन्ध्यायां मैथुने ग्रस्रे शिवरात्र्यां च भोजने कूटसाक्षे न्यासारे सन्ध्याहीने द्विजे तथा शिवहीनं मुखं यस्य नोपकर्ता क्षमोऽपि सन् पर्वणि क्षीफलस्यैव त्रोटने भक्षणे असम्पूज्य शिवं भस्म रहितक्षान् भुकं च यतेषां पातकं मे स्यानागच्छेयं पुनर्यदि सुतवाच इति श्रुत्वा वचस्तस्य गच्छीघ्रं समाव्रज स व्याधेनैव मुक्तस्तु जलं पीत्वा गतो मृग ते सर्वे मिलितास्तत्र स्वाक्षमे कृत्सुप्रणवृतान्त चैव त्वं सर्वं श्रुत्वा स्म्यक् परस्परं गन्तव्यं निश्चयेनेति सत्यपाशेन यन्त्रिता आक्षस्य बालकांस्तत्र गन्तुमुत्कण्ठितास्तदा मृगी ज्येष्ठा च या तत्र स्वामिनं वाक्यं ब्रवीत् त्वां विना बालकाहात्र कथं स्थास्यन्ति वै मृग प्रथम तु मया तत्र प्रतिज्ञा च कृता प्रभो तस्मान्मया च गन्तव्यं भवद्वां यतामिह इति तज्जनं श्रुत्वा कनिष्ठा वाक्यं ब्रवीत् अहं त्वत्सेविका चाद्य गच्छामि स्थीयतां त्वया तच्छ्रुत्वा च मृगप्राह गम्यते तद्वै मया भवत्यो तिष्ठतां चात्र मातृतः शिशुर्क्षणं ततत्स्वामिन् वचनं श्रुत्वा मेना ते तन्धर्मतः प्रचुकृत्या स्वभर्तारं वैधवे जीवितं च धिक् बालानाक्षास्य तास्तत्र सम्पर्य सहवासिनः गतास्ते सर्व एवाशु यत्रास्ते व्याधसत्तम ते बालापि सर्वे वै विलोकयानुसमागता तेषां या गति स्यादेहास्माकं सा भवद्विति तान् दृष्ट्वा हर्षितो व्याधो बाणं धनुषि सन्दधे पुनक्ष जलपत्राणि पतितानि शिवोपरि तेन जाता चतुर्थस्य पूजायामस्य वैशुभा तस्य पापं तदा सर्वं भस्मसाद भवत्क्षणात् मृगो मृक्षोचु शीघ्रं वै व्यात्सतम् अस्माकं सार्थकं देहं कुरु त्वं हि कृपा कुरु
इति तेषां वचा श्रुत्वा व्याधो विस्मयमागता शिवपूजा प्रभावेन ज्ञानं दुर्लभमाप्तवान् अते सन्धन्या मृगाक्षैव ज्ञानहीना सुसम्मता स्वीयेनैव शरीरेण परोपकरणे रता मनुष्यं जन्म सम्प्राप्य साधितं किमयाधुना परकीयं च सम्पीडितश्च शरीरं पोषितं मया कुटुम्बं पोषितं नित्यं कृत्वा पापन्यनीकष इमं पापानि हा कृत्वा का गतिर्मे मे भविष्यति कां वा गतिं गमिष्यामि पातकं जन्मतः कृतम् इदानीं चिन्तयाम्येवं दिग्धितश्च जीवनं मम इति ज्ञानं समापन्नो बाणं सुन्वार्यंस्तदा गम्यतां च मृगश्रेष्ठा धन्यास्थ इति चाब्रवीत् इत्युक्ते च तदा तेन प्रश्नः शङ्करस्तदा पूजितं च स्वरूपं हि दर्शयामास सम्मतं संस्पृश्य कृपया शम्भुस्तं व्याधं प्रथितो ब्रवीत् वरं ब्रूहि प्रसन्नोऽस्मि व्रतेनानेन भिल्लक व्याधोऽपि शिवरूपं च दृष्ट्वा मुक्तो भवक्षणात् पपात शिवपादाग्रे सर्वप्राप्तमिति ब्रुवन् शिवोऽपि सुप्रसन्नात्मा नाम दत्त्वा गुहेति च विलोक्य तं कृपदृष्ट्वा तस्मै दिव्यान् वरान् दत्तात् शिवोवाच शृणु व्याध्यागतभोगास्त्वं भ्रूढक्ष्व दिव्यान्यथेप्सितान् राजधानी समाक्षिप्य शृङ्गेरपुरे पराम् अन्पाया वंशवृद्धि शलाग्निये सुरैरपि गृहे रामस्त्वव्याधः समायास्ति निश्चितं करिष्यति त्वया मैत्रीं मदसहकारका मत्सेवासक्तचेता सत्वं मुक्तियास्यसि दुर्लभाम् सुतवाच एतस्मिन्नन्तरे ते तु कृत्वा शङ्करदर्शनं सर्वप्रणम्य सन्मुक्तिं मृगयोने प्रपेदिरे विमानं च समारुह दिव्यदेहा गतास्तदा शिवदर्शनमात्रेण शापमुक्ता दिवङ्गता व्याधेश्वर शिवो जात पर्वते हार्बुदाचले दर्शनात् पूजनात् सद्यो मुक्तिप्रदायका व्याधोऽपि तदिनानूनं भोगान् सुरसतं भुक्त्वा रामकृपां प्राप्य शिवसायुज्यमाप्तवान् अज्ञानात् स व्रतश्चैतत् सायुज्यमाप्तवान् किं पुनर्भक्तिसम्पन्ना यान्ति तन्मयतां शुभां विचार्य सर्वशास्त्राणि धर्माक्षेवाप्यनेकशा शिवरात्रिव्रतमिदं सर्वोत्कृष्टं प्रकीर्तितं व्रतानि विविधानि यत्र तीर्थानि विविधानि च दानानि च विचित्राणि मखाक्ष विविधास्तथा तपांसि विविधान्येव जपाक्षेवाप्यनेकशा नैतेन समता यान्ति शिवरात्रिव्रतेन च तस्माच्छुभतरम् चैतत्कर्तव्यं हितमीप्सुभिः शिवरात्रिव्रतं दिव्यं भुक्तिमुक्तिप्रदं सदा एतत् सर्वं समाख्यातं शिवरात्रिव्रतं शुभं व्रतराजेति विख्यातं किमन्यच्छ्रोतुमिच्छसि इति श्रीशिवमहापुराणे कोटि चतुर्था कोटि रुद्रसहितामव्यादेश्वर महात्म्ये शिव रात्रि व्रत महात्म्य वर्णन नाम ४४ अध्याय।